सर्वेभ्यो नमः। मित्राणि, अहम् अत्र ऑनलाइन माध्यमेन संस्कृत भाषां पाठयामि निःशुल्क रूपेण। संस्कृत भाषायाम् अहं संस्कृत साहित्यं पाठयामि, संस्कृत व्याकरणं पाठयामि, इतोपि अन्यान् ग्रन्थान् अपि पाठयामि। शोभनम्। अद्य अस्मिन् चलदृश्ये संस्कृतेन एव वक्ष्यामि, शनैः शनैः। मम उद्देश्यं वर्तते यत् अस्माकं सर्वे ये पाठकाः सन्ति, पाठिकाः वा, ते सर्वे सरल संस्कृत संभाषणेन संस्कृत भाषायां निपुणाः भवेयुः। सरल संस्कृत भाषायां, जटिल भाषायां न। यत् किमपि वक्तुम् इच्छा अस्ति तत् संस्कृत संभाषणेन प्रकाशनं भवेत्। तादृशी निपुणता अस्माकं पाठकेषु भवेत् इति अस्माकं हार्दिकी इच्छा, अस्माकं च संस्थायाः उद्देश्यम्। तदर्थम् अत्र अहम् अन्ये च पुरुषार्थं कुर्वन्ति, अत्र पाठयन्ति। शोभनम्। परन्तु प्रश्नः भवति कि पाठकाः संस्कृत संभाषणे कथं निपुणाः भवेयुः। निपुणता प्राप्तेः सामान्य रूपेण केचित् उपायाः वर्तन्ते। एकः उपायः अस्ति संस्कृत पुस्तकानां पठनम्। संस्कृत पुस्तकानि सन्ति, संस्कृत विषयम् आधृत्य लिखितानि पुस्तकानि सन्ति, तेषाम् अध्ययनम्। द्वितीयः उपायः अस्ति लेखनम्। संस्कृत वाक्यानां लेखनेन अभ्यासः। तृतीयः उपायः अस्ति श्रवणम्। संस्कृत भाषायाः श्रवणम्। चतुर्थः अन्तिमश्च उपायः वर्तते भाषणम्। संस्कृत भाषायाः वाक्यानां भाषणम्। भाषणं नाम वदनम्, उच्चारणम्। एते चत्वारः उपायाः सन्ति संस्कृत भाषायां निपुणतायाः प्राप्त्यर्थः। शोभनम्। अत्र संस्कृत पुस्तकानि भवन्तः भवत्यश्च पठन्ति, लेखनमपि कुर्वन्ति, अहं कारयामि, अभ्यासं कारयामि, यदा पाठयामि तदा। अपि च श्रवणं संभाषणम् अवशिष्टम् अस्ति। तर्हि
संभाषणं तु स्वयमेव कर्तव्यं भवति। श्रवणं कथं भवेत्? श्रवणं तु तदा भवति यदा अन्यः जनः कश्चित् संस्कृतवाक्यानाम् उच्चारणं करोति। परं भवतां समीपे कोऽपि संस्कृत भाषकः नास्ति, संस्कृत भाषायाः वक्ता नास्ति, तर्हि श्रवणम् असम्भवम्। उच्चारणमपि संस्कृत वाक्यानाम् उच्चारणम् अपि असम्भवम् अस्ति। यतोहि भवतां समीपे कोऽपि जनः एव नास्ति। यदि भवान् संस्कृत वाक्यानाम् उच्चारणं करोति कोऽपि अवगन्तुं न शक्नोति, तर्हि निरर्थकः प्रयासः। तस्मात् एकस्य उपायस्य पूर्त्यर्थम् अहम् एतस्याः श्रृङ्खलायाः आरम्भं करोमि। श्रवणम्। अस्यां श्रृङ्खलायाम् अहं संस्कृत भाषया स्वविचाराणि या स्वविचारान् प्रकटीकरिष्यामि, अथवा किमपि पुस्तकं स्वीकृत्य तत्र लघुकथादि वर्णिताः सन्ति, ततः कथादिकं श्रावयिष्यामि। श्रवणं तदा श्रवणं भविष्यति। किं भविष्यति? श्रवणं। यदा श्रवणं भवति तदा स्वयमेव इतः जिह्वा उच्चारणं करोति। यत् अस्माकं कर्णौ शृणुतः तत् जिह्वा शनैः शनैः स्वयमेव उच्चारयति विना रटनेन, विना स्मरणेन। यत्किमपि वयं नैरन्तर्येण श्रवणं कुर्मः, केषाञ्चित् दिनानाम् अनन्तरं जिह्वा तान् शब्दान् स्वयमेव उच्चारयति। एषः प्रत्यक्षः। अस्तु, तो एतस्यां श्रृङ्खलायाम् एतत् कार्यं भविष्यति। निवेदनम् अस्ति, सर्वे पाठकाः एतस्याः श्रृङ्खलायाः सर्वाणि चलदृश्यानि वीडियो इति पश्यन्तु, श्रवणं कुर्वन्तु। अस्तु, अद्य एकां कथां श्रावयामि। मम पार्श्वे एकं पुस्तकम् अस्ति, तत्र एषा कथा वर्णिता अस्ति। कथायाः विषयः अस्ति साधूनां जीवनं। किं? साधूनां जीवनम्। अर्थात ये साधवः जनाः भवन्ति तेषां जीवनं कीदृशं भवति तत् अधिकृत्य लिखिता अस्ति। लघ्वी कथा अस्ति, दीर्घा नास्ति। श्रवणम्। गंगातीरे एकः साधुः आसीत्। ध्यानेन शृणोतु, पुनः विचारयतु, अस्य अर्थः किं भवति। गंगातीरे एकः साधुः आसीत्। सरलम् अस्ति, व्याख्यानस्य आवश्यकता नास्ति। गंगातीरे एकः साधुः आसीत्।
सः साधुः बहु उपकारं करोति स्म। करोति स्म। स्म यदा प्रयुज्यते तदा पूर्व क्रियापदस्य अर्थः कस्य कालस्य भवति? भूतकालस्य। करोति स्म अस्य अर्थः भूतकालः भवति। क्रिया भूतकालस्य सूचिका भवति। सः साधुः बहु बहु अत्यधिकम् उपकारं करोति स्म। यः अपकारं करोति तस्य अपि उपकारं करोति स्म सः। ध्यान श्रुत। यः कोऽपि जनः अपकारं करोति, अपकारं करोति तदा सः साधुः तस्य अपि उपकारं करोति स्म। प्रतिदिनं सः गंगा नद्यां स्नानं करोति स्म। सरलमस्ति। और अहमपि शनैः शनैः वदामि तर्हि सर्वेषां शब्दानां स्पष्ट रूपेण श्रवणं भवति। पुनः अर्थं विचारयतु, चिन्तयतु। अत्र एषा विभक्तिः अस्ति, एतद् वचनम् अस्ति। पुनः अग्रे शब्दः अस्ति, तत्र का विभक्तिः अस्ति, किं वचनम् अस्ति, पुनः कः सम्बन्धः भवति, एवं विचारयतु। शोभनम्। प्रतिदिनं सः गंगा नद्यां स्नानं करोति स्म। एकस्मिन् दिने सः स्नानं कर्तुं नदीं गतवान्। नदी प्रवाहे एकं वृश्चिकं दृष्टवान्। वृश्चिकं नाम बिच्छू। नदी प्रवाहे एकं वृश्चिकं दृष्टवान्। स तं हस्तेन गृहीतवान्। सः साधुः तं वृश्चिकं स्वहस्तेन गृहीतवान्। तीरे स्थापयितुं प्रयत्नं कृतवान्। तीरे। किन्तु वृश्चिकः साधुपुरुषस्य हस्तम् अदशत्। अदशत्। साधुः वृश्चिकं त्यक्तवान्। यदा वृश्चिकः साधोः हस्तम् अदशत् तदा स्वयमेव सः साधु वृश्चिकं त्यक्तवान्। वृश्चिकः जले अपतत्। पुनः साधुः वृश्चिकं गृहीत्वा तीरे स्थापयितुं प्रयत्नं कृतवान्। पुनः द्वितीयवारं पुनः वृश्चिकः हस्तम् अदशत्। एवं अनेकवारं साधुः वृश्चिकं गृहीतवान्। वृश्चिकः अपि अदशत्। पुनः पुनः। नदी तीरे कश्चन पुरुषः आसीत्। तत्रैव नद्याः तीरे अन्यः कोऽपि पुरुषः आसीत्।
साधु महाराज अयं वृश्चिकः दुष्टः सः पुनः पुनः दशति भवान् किमर्थं तं हस्ते वृथा स्थापयति वृश्चिकं त्यजतु इति उक्तवान् सः पुरुषः। वृश्चिकः क्षुद्रः जन्तुः दशनं तस्य स्वभावः सः स्वस्वभावं न त्यजति। अहं तु मनुष्यः स साधु कथयति वृश्चिकः तु क्षुद्रजन्तुः अस्ति परम् अहं तु मनुष्यः अहं मम परोपकार स्वभावं कथं त्यजामि इति साधुः तं पुरुषम् उक्तवान्। यः अपकारिणाम् अपि उपकारं करोति सः एव साधुः भवति। अस्याः कथायाः का शिक्षा अस्ति अस्याः कथायाः यः जनः यः मनुष्यः अपकारिणाम् अपि उपकारं करोति सः जनः एव साधुः भवति। शोभनम्। इदानीं मया एषा कथा श्राविता। अस्याः कथायाः हिंदी अर्थस्य वाचनस्य आवश्यकता नास्ति। भवन्तः भवत्यश्च स्वयमेव अर्थस्य विचारं कुर्वन्तु शनैः शनैः। यदा पुनः पुनः श्रवणं भवति तदा बुद्धौ संस्कारः आगच्छति। शोभनम्। अस्तु, तो अत्रैव विरमामि। पुनः नूतन विषयं स्वीकृत्य भवतीनां च पुरतः आत्मानः उपस्थापितं करिष्यामि। शोभनं। पुनः अभ्यासं करोतु, श्रवणं करोतु। सर्वेभ्यो नमः।